नमस्कारः, मम नाम अर्चना ज्योयिस्, नृत्यकलाविदा अहम्, चित्रनटी अपि, संस्कृतप्रेमी अपि। पत्राचारसंस्कृतपाठाध्ययनेन मम संस्कृतज्ञानं वर्धमानमस्ति। संस्कृतभारती मल्लेश्वरभागस्य छात्रा अहम्। संस्कृताध्ययनेन संस्कृतिपरिचयोऽपि भवति, आत्मसन्तोषमपि भवति। अहं केवलं भरतनाट्यकलाविदा न, सङ्गीतमपि अभ्यस्यन्ती अस्मि। सङ्गीताभ्याससमये साहित्यविषये सन्देहनिवारणं भवति शिक्षकैः, एवं संस्कृतविषये जिज्ञासा अधिका भवति। चलनचित्रे अभिनयं क्रियमाणायाः मम सम्भाषणे उच्चारणासामर्थ्यं, स्पष्टता च अधिका जाता। मम विज्ञापनम् एवम् अस्ति, सर्वे स्वस्वक्षेत्रे कृषिं कुर्वन्तः संस्कृतस्य अध्ययनं कुर्वन्तु, महदानन्दं प्राप्नुवन्तु च। जयतु संस्कृतं, जयतु भारतम्। नमस्कारः, मम नाम अर्चना ज्योयिस्, नृत्यकलाविदा अहम्, चित्रनटी अपि, संस्कृतप्रेमी अपि। पत्राचारसंस्कृतपाठाध्ययनेन मम संस्कृतज्ञानं वर्धमानमस्ति। संस्कृतभारती मल्लेश्वरभागस्य छात्रा अहम्। संस्कृताध्ययनेन संस्कृतिपरिचयोऽपि भवति, आत्मसन्तोषमपि भवति। अहं केवलं भरतनाट्यकलाविदा न, सङ्गीतमपि अभ्यस्यन्ती अस्मि। सङ्गीताभ्याससमये साहित्यविषये सन्देहनिवारणं भवति शिक्षकैः, एवं संस्कृतविषये जिज्ञासा अधिका भवति। चलनचित्रे अभिनयं क्रियमाणायाः मम सम्भाषणे उच्चारणासामर्थ्यं, स्पष्टता च अधिका जाता। मम विज्ञापनम् एवम् अस्ति, सर्वे स्वस्वक्षेत्रे कृषिं कुर्वन्तः संस्कृतस्य अध्ययनं कुर्वन्तु, महदानन्दं प्राप्नुवन्तु च। जयतु संस्कृतं, जयतु भारतम्।